श्री गुरुभ्यो नमः। हरि ओं श्री परमगुरुभ्यो नमः। हरि ओं श्रीमदानंदतीर्थ भगवत्पादाचार्येभ्यो नमः। हरि ओं। अथ श्री ब्रह्मण्यतीर्थ मंगलाष्टकम्। श्रीमानत्र दिवाकरः करुणया ब्रह्मौघवाञ्छाकृते श्रीमत्पूगवनान्वयावयतिलकात् रामार्यविप्रोत्तमात् लब्ध्वा जन्मनृसिंहसेवनरतः क्षोणीषु चिन्तामणिः श्रीब्रह्मण्य इतीरितः स भुविनः कुर्यान्मुनिर्मङ्गलम्। पूर्वं शुभ्रतनकलानिधिरसौ लीडस्तमोज्जिह्वया मालिन्यस्य वसो यदीय यशसं त्रैलोक्यगानां करैः धावल्यं पुनराप्तवान् अपि ह्रसत् अन्यः प्रभालाभतः श्रीब्रह्मण्ययतीश्वरः स भुविनः कुर्यात् परं मङ्गलम्। यद्वादादिविदः सिंहनादमतुलं वादीन्द्रदन्तावलाः शृण्वन्तः किल दूरतोऽपि चकितो दिक्कन्दरं प्राद्रवन् सोऽयं श्रीयतिराजशूरमृगराट् वृन्दावने संवसन् श्रीब्रह्मण्यवराभिदः स भुविनः कुर्यात् परं मङ्गलम्। यस्य श्रीकरपङ्कजाधृतमहामन्त्राक्षतैः साधिताः सर्वेऽभीष्टचयाः सुरद्रुमवरैः दातुं न शक्या हि ते यद्वृन्दावनमृत्तिका धृतिरहो खूरग्रहोद्भञ्जिका श्रीब्रह्मण्यवराभिदः स भुविनः कुर्यात् परं मङ्गलम्। श्रीभास्वानपरो गुरुगुणः स्तोमस्य संभेदवो गोविश्चित्रसुवर्णरम्यतनुभिः साद्वब्ध संहर्षकः किञ्चातिग्मरुचिर्मनुष्यसदृशं हर्षेण दृश्याकृतिः श्रीब्रह्मण्यवराभिदः स भुविनः कुर्यात् परं मङ्गलम्। संसाराम्भुनिधौ तरङ्गनिचयैः सन्ताडितानां सतां नित्यं पारमितः परं मृगयताम् आलम्बनापेक्षितां ज्ञानाभिक्यदृढोडुपेन विलसन् सन्तारको नाविकः श्रीब्रह्मण्यवराभिदः स भुविनः कुर्यान्मुनिर्मङ्गलम्। यद्वृन्दावनमिन्दिरे स करुणावृन्दस्य सन्दायकं मन्दारद्रुमवज्जनेष्टनिचयं सम्पादयन् पावनं सान्द्रानन्दकदम्बमूर्तिरुचिरं सद्वृन्दसंसेवितं श्रीब्रह्मण्यवराभिदः स भुविनः कुर्यान्मुनिर्मङ्गलम्। सेव्या कण्वनदी पवित्रसलिला रामप्रमेयो हरिः क्षेत्रं ज्ञानसुमण्डपाख्यमनिशम् अब्बूरुनाम्नास्ति यत् तत्रम्यस्थलभूषणं वरगुरोः वृन्दावनं तद्गतः श्रीब्रह्मण्ययतीश्वरश्च भुविनः कुर्यात् परं मङ्गलम्। इत्येतद्वरमङ्गलाष्टकमिदं श्रीश्रीनिवासोदितं सर्वाभीष्टकरं प्रभातसमये भक्त्या पठन् मानवः माङ्गल्यादिशुभक्रियासु च वदन् ब्रह्मण्यकारुण्यतः सुज्ञानं विविधार्थसिद्धिमपि सः प्राप्नोत्यसौ मङ्गलम्। इति श्री श्रीनिवासतीर्थकृतं श्रीब्रह्मण्यतीर्थमङ्गलाष्टकं सम्पूर्णं। श्रीकृष्णार्पणमस्तु।